श्रीसुक्तसारा लक्ष्मीस्तोत्रम्। हिरण्यवर्णां हिमरौन्यहारां चन्द्रां त्वदीयां च हिरण्यरूपां लक्ष्मीं मृगीरूपधरां श्रियं त्वं मदर्थमाकारय जातवेदः। यस्यां सुलक्ष्या महमागतायां हिरण्यघोष्वात्मजमित्रदासान् लभेयमाशु ह्यनपायिनीं तां मदर्थमाकारय जातवेदः। प्रत्याह्नये तामहमश्वपूर्णां देवीं श्रियं मध्यरतां समीपं प्रबोधिनीं हस्ति संबृहते नाहुता मया सा किल सेवतां मम। कांसोऽस्मितां तामिह्यद्वर्णामाद्रां सुवर्णावर्णां ज्वलन्तीं तृप्तां हि भक्तानत तर्पयन्तीमुपह्ययेऽहं कमलासनस्थां लोके ज्वलन्तीं यशसा प्रभासां चन्द्रामृदामुत देवजुष्टां तां पद्मरूपां शरणं प्रपद्ये श्रियं वृणे त्वं व्रजतामलक्ष्मीः। वनस्पतिस्ते तपोसोदिजाते वृक्षोत बिल्वस्तरुणार्कवर्णे फलानि तस्य त्वदनुग्रहेण माया अलक्ष्मीश्च नदन्तु बाह्याः। उपेतु मां देवसखः कुबेरः सा दक्षकन्या मणिना च कीर्तिः जातोऽस्मि राष्ट्रे किल मर्त्यलोके कीर्तिं समृद्धिं च ददातु मह्यं। चुत्रुत्कृशाङ्गी मलिनामलक्ष्मी तवाग्रजां तामुतनाशयामि सर्वामभूतिं ह्यसमुद्विबम्बे गृहाच्च निष्कासय मे द्रुतं त्वं। केनाप्यदर्शान्मत गन्धचिह्नां पृष्ठां गवाश्वादियुतां च नित्यं पद्मालये सर्वजनेश्वरीं तां प्रत्याह्नयेऽहं खलु मत्समीपं। लभे महि श्रीमनसश्च कामं वाचस्तु सत्यं च सुकल्पितं वै अनन्यस्य भक्ष्यं च पयः पशूनां सम्पद्वि मय्याश्रयतां यशश्च मयि प्रसादं कुरु कर्दमं त्वं प्रजावती श्रीरभवत्वया हि कुले प्रतिष्ठापय मे श्रियं वै त्वन्मातरं तामुत पद्ममालं स्निग्धानि चापोभिसृजन्वज्रं चिक्लीतवासं कुरु मुग्धहे त्वं। कुले श्रियं मातरमाशु मेद्य श्रीपुत्र संसायतां च देवीतीं तां पिङ्गलां पुष्करिणीं च लक्ष्मीमाद्रां च पुष्टिं शुभपद्ममालां चन्द्रप्रकाशां च हिरण्यरूपां मदर्थमाकारय जातवेदः। आद्रां तथा यष्टिकरां सुवर्णां तां यष्टिरूपामत हेममालां सूर्यप्रकाशां च हिरण्यरूपां मदर्थमाकारय जातवेदः। यस्यां प्रभूतं कनकं च गावो दास्यस्तु रङ्गात् पुरुषांश्च सत्यां विन्देयमाशु ह्यनपायिनीं ता मदर्थमाकारय जातवेदः। श्रीः पञ्चदश श्लोकं सूक्तं पौराणमन्वहं यः पठेत् जुहुयाच्चाद्यं श्रीयुतः सततं भवेत्।